श्रीगुरुभ्यो नमः। हरिः ओम्। मारुतमसि असि मरुतां मरुतामसि मारुतं मारुतमसि मरुतामोजः ओजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपाम् अपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धाराम् धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतः मरुतो रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतः श्येनं मरुतो रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतश्चेनमायिनं मायिनग्गिश्चेनं मरुतो रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतश्चेनमायिनं मनोजवसं मनोजवसमायिनग्गिश्चेनं मरुतो रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतश्चेनमायिनं मनोजवसं वृषणं मनोजवसमायिनग्गिश्चेनं मरुतो रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतश्चेनमायिनं मनोजवसं वृषणगं सुभृक्तिं वृषणं मनोजवसमायिनग्गिश्चेनं मरुतो रमयत भिन्धि धारामपामोजो मरुतामसि मारुतं मारुतमसि मरुतामोजोपान् धारां भिन्धि रमयत मरुतश्चेनमायिनं मनोजवसं वृषणगं सुभृक्तिम्। ॐ स्वस्ति।